CIET NCERT द्वारा प्रस्तुतम् अस्ति अष्टकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। पृष्ठसङ्ख्या 61। षष्ठः पाठः डिजिभारतं युगपरिवर्तनम्। पृष्ठस्य दक्षिणतः एकं स्कैनर् अस्ति। एतस्य पाठस्य अधिकाधिकं ज्ञानार्थाय भवान् स्कैनं कर्तुं शक्नोति। अस्माकं देशः भारतं न केवलं संस्कृतक्षेत्रे समृद्धम्, अपि तु नित्यम् आविष्कारैः कीर्तिं लभते। अद्य सम्पूर्णविश्वे डिजिटल् भारतम् इत्यस्य चर्चा श्रूयते। एकस्यैव पिञ्जस्य नोदनेन सर्वं नागरिकसौविध्यं लभ्यते। अनेन भारतीयानां जीवनम् अधिकं सरलं जायमानम् अस्ति। डिजिटल् पटले सम्पूर्णा वसुधा कुटुम्बवत् अस्ति। अधुना वयं भारतस्य डिजिटल् प्रगतेः विषये पठामः। एतस्मिन् पृष्ठे डिजिटल् भारतस्य चिह्नम् अपि अस्ति। एतस्य ध्येयवाक्यमस्ति सशक्तीकरणार्थं शक्तिः। एतस्मिन् पृष्ठे एकं चित्रम् अस्ति। एतस्मिन् चित्रे नवदेहलीस्थितः प्रधानमन्त्रीसङ्ग्रहालयस्य विषये शिक्षकः छात्रान् बोधयन्ति। नवदेहलीस्थितः प्रधानमन्त्रीसङ्ग्रहालयः अत्र विविधाः डिजिटल् प्रौद्योगिक्याः प्रदर्शिताः सन्ति। सर्वे उत्सुकतया सङ्ग्रहालये प्रदर्शितानि वस्तूनि पश्यन्ति। पृष्ठसङ्ख्या 62। एतस्मिन् पृष्ठे अध्यापकः सर्वे छात्राः चर्चां संवादं च कुर्वन्ति। अध्यापकः बालाः, प्रधानमन्त्रीसङ्ग्रहालये युष्माकं सर्वेषां स्वागतम्। अत्र विविधाः डिजिटल् प्रौद्योगिक्याः प्रयुक्ताः सन्ति। सा आनन्दं सावधानं च पश्यन्तु। अनन्तरम् एतस्य उपरि चर्चां करिष्यामः। सर्वे बालाः प्रदर्शितानि विविधानि वस्तूनि उत्साहेन पश्यन्ति, अनुभवन्ति, परस्परं चर्चाम् अपि कुर्वन्ति। सर्वे छात्राः अद्भुतं महोदय! अत्र होलोग्राम् द्वारा प्रधानमन्त्रिणः भाषणं श्रूयते, दृश्यते च। प्रत्यक्षमेव प्रधानमन्त्री अत्र उपविष्टः इति भासते। यशिका: सत्यम्, अहमपि होलोग्रामं दृष्टवती। अनेन दिवङ्गताः नेताराः अपि जीविताः इव दृश्यन्ते। अथर्वः: अत्र वर्धिता वास्तविकता, आभासीया वास्तविकता च इत्यभ्यां सम्बन्धानि उपकरणानि अपि सन्ति। अनेन ऐतिहासिकवृत्तानि प्रत्यक्षम् इव अनुभूयन्ते। भारतीयस्वतन्त्रतासङ्ग्रामं दृष्ट्वा अस्माकं पूर्वजनानां सङ्घर्षः कियान् विशालः आसीत् इति ज्ञायते। भास्करः: अहम् अत्र कृत्रिमबुद्धि आधारितं संवादयन्त्रं दृष्टवान्। एतत् यन्त्रम् अस्माकं सर्वविधप्रश्नानाम् उत्तराणि ददाति। वैदिका: अहो, डिजिटल् प्रक्षेपणचलच्चित्रं दृष्ट्वा अहं विस्मिता अभवम्। अत्र सम्पूर्णस्य भारतस्य विकासयात्रा प्रदर्शिता अस्ति। श्रेया: एषः कश्चन अपूर्वः अनुभवः अस्ति, यश्च चिरकालपर्यन्तं स्मरणीयः भविष्यति। सर्वे छात्राः: मान्यवर, वयं सर्वे एतस्मिन् सन्दर्भे चर्चां कर्तुम् इच्छामः। किं कक्षां प्रति चलामः? अध्यापकः: उत्तमः विचारः, चलामः तावत्। सर्वे मिलित्वा गच्छन्ति। सर्वे कक्षायाम् उपविष्टाः। सर्वे छात्राः: अहो, सङ्ग्रहालयस्य अद्भुतः अनुभवः प्राप्तः। अध्यापकः: बालाः, अस्मिन् सङ्ग्रहालये
उपस्थापितं ज्ञानम् अद्भुतम् एव। डिजिटल् योजनायाः प्रभावः दैनन्दिने जीवने अपि दृश्यते। सर्वे छात्राः आं मान्यवर, वयम् इमं प्रभावं ज्ञातुमिच्छामः। पृष्ठसङ्ख्या 63। एतस्मिन् पृष्ठस्य उपरि एकं कक्षायाः चित्रम् अस्ति। कक्षायां शिक्षकः छात्रान् प्रधानमन्त्री संग्रहालयस्य प्रभावः बोधयति। अध्यापकः: उत्तमम्। अस्माकं दैनिकं जीवनं डिजिटल् इत्यनेन प्रवर्तितं प्रभावितं च भवति। अस्य क्षेत्रं व्यापकम् अस्ति, यथा डिजिटल् शासनं, स्वास्थ्यसेवा, शिक्षणं, वित्तीयं समावेशनम् इत्यादीनि क्षेत्राणि। यशिका: अहं स्वयं डिजिलॉकर् इत्यस्य उपयोगं करोमि। मम आधारपत्रं, विद्यालयीयं प्रमाणपत्रं च तत्र सुरक्षितम् अस्ति। अथर्वः: मम पितरौ फास्टैग् इत्यस्य उपयोगं कुरुतः। अनेन राजमार्गेषु स्वचलितविविधान् मार्गशुल्कस्य सङ्ग्रहणं शीघ्रं भवति। भास्करः: अहम् एकीकृत धनदेयप्रत्यर्पणम् अन्तर्फलकस्य उपयोगं करोमि। अनेन मम पितरौ अपि त्वरया मह्यं धनं प्रेषयितुं शक्नुतः। अध्यापकः: उत्तमम्। वित्तीयसमावेशनस्य क्षेत्रे UPI, रुपे कार्ड्, जनधनयोजना इत्यादीनि बहूनि साधनानि सन्ति। अधुना आपणेषु वस्तुक्रयणार्थं साक्षात् मुद्रायाः आवश्यकता न अस्ति। मुद्रारहित विनिमयसन्दर्भे विश्वे भारतस्य अग्रगण्यं स्थानम् अस्ति। राघवः: डिजिटल् योजना भारतस्य काचित् महत्त्वाकाङ्क्षाणीं योजना अस्ति। पृष्ठसङ्ख्या 64। एतस्मिन् पृष्ठस्य मध्ये 3 चित्राणि सन्ति। प्रथमचित्रे जनऔषधस्य चित्रम् अस्ति। चित्रे एकः व्यक्तिः ऑनलाइन माध्यमेन विक्रयकं धनं ददाति। द्वितीयचित्रे एकः बालकः अन्तर्जालमाध्यमेन पठति। तृतीयचित्रे कारयानं फास्टैग् माध्यमेन मार्गस्य शुल्कं स्वयमेव ददाति। अध्यापकः: आम् राघव, एषा भारतसर्वकारस्य विशिष्टा महत्त्वाकाङ्क्षिणी योजना अस्ति। राष्ट्रं डिजिटल् रूपेण सुशक्तं भवेत् इत्येव अस्याः योजनायाः लक्ष्यम्। डिजिटल् शक्तिः सर्वजनान् सुशक्तान् कुर्यात् इति अस्माकं ध्येयम्। श्रेया महोदय, अस्य स्वरूपं किञ्चित् स्पष्टीकरोतु। अध्यापकः: अवश्यम्। पश्य, डिजिटल् शासनसेवायाः अन्तर्गतं डिजिलॉकर्, आधार, पैन कार्ड इत्यादीनां डिजिटल् सङ्ग्रहणम्, ई-शासनपटलं यथा उमङ्ग, माइगव, जैम इत्यादयः ऑनलाइन टीकाकरण पञ्जीकरणार्थं कोविन पटलम् अस्ति। यशिका: किन्तु यदि ग्राम्यक्षेत्रे अन्तर्जालस्य समस्या अस्ति तर्हि तत्र कथम् एतेषां सेवानाम् उपयोगः भविष्यति? पृष्ठसङ्ख्या 65। श्रेया: मान्यवर, मया श्रुतं यत् सर्वकारः अन्तर्जालस्य उत्तरोत्तरं विस्ताराय कार्यं करोति। अनेन ग्राम्यक्षेत्रे अपि उच्चगतेः जालस्य उपलब्धिः भविष्यति। भास्करः: बहु समीचीनम्। एतासां सेवानाम् उपयोगः शिक्षायाः माध्यमेन अधिकाधिकं प्रचारणीयः। अध्यापकः: सत्यं। शिक्षायाः क्षेत्रे दीक्षा, स्वयंप्रभा, ई-पाठशाला, भारतीय राष्ट्रीय डिजिटल पुस्तकालयाः, निष्ठा, PM ई-विद्या,
निःशुल्क डिजिटल शैक्षिक मंचः इत्यादीनाम् उपयोगः करणीयः। अथर्वः आचार्यः किं कृषिक्षेत्रे अपि डिजिटल भारतस्य योगदानम् अस्ति? अध्यापकः आम्, ई-नाम पीएम किसान अनुप्रयोगः, ड्रोन प्रौद्योगिकी इत्यादीनि पटलानि सन्ति। यशिका बहु सम्यक्, किन्तु डिजिटल इत्यस्य वाणिज्ये कीदृशः प्रभावः अस्ति? अध्यापकः आभासीये पटलम् अनुप्रयोगः च इत्यतयोः माध्यमेन आभासीयम् ऑनलाइन विक्रयणं भवति। अशुप्रतिक्रियः कूटः इत्याधारितं विनिमयश्च भवति। सर्वे वयं धन्यः मान्यवर, अस्मिन् सन्दर्भे वयं भवद्भिः पठिताः। वयम् अपि भारतं डिजिटल भारतं कर्तुं प्रयत्नः करिष्यामः। अध्यापकः उत्तमं, किन्तु अस्माभिः संगणकसुरक्षाविषये अपि चिन्तनीयम्। अनेकविधाः संगणक अपराधाः भवन्ति। जनाः प्रायशः लोभात्, भयात् वा संगणक अपराधेन पीडिताः भवन्ति। भास्करः एतस्मिन् विषये जनाः जागृताः भवेयुः, तदर्थम् अपि उपायः चिन्तनीयः। अध्यापकः सत्यं कथितम्, अनेन प्रकारेण डिजिटल क्रान्तो भारतम् अग्रगण्यं राष्ट्रं भविष्यति। सर्वे कृतज्ञाः। वयं गुरुवर, वयं डिजिटल भारतं समृद्धं कर्तुं योगदानं करिष्यामः। सर्वे मिलित्वा गायन्ति। सर्वं विकसितं भाति डिजिटल भारते अधुना, जीवनस्य च सौकर्यं सहसा लभते जनः, जीवनस्य च सौकर्यं सहसा लभते जनः। पृष्ठसङ्ख्या 66। एतस्मिन् पृष्ठे एका तालिका अस्ति। तालिकायाः पञ्चभागं सन्ति। शब्दः, अर्थः, हिंदी, इंग्लिश, मातृभाषाया अर्थं लिखत्। वयं शब्द अर्थान् जानीमः। शब्दः संग्रहालयः, अर्थः वस्तुसंग्रहगृहं, हिंदी संग्रहालय, इंग्लिश म्यूजियम, मातृभाषाया अर्थं लिखत्। शब्दः होलोग्राम, त्रिवयं प्रतिमूर्तिः, हिंदी होलोग्राम, इंग्लिश होलोग्राम, मातृभाषाया अर्थं लिखत्। शब्दः वर्धिता वास्तविकता, अर्थः संवर्धिता वास्तविकता, हिंदी संवर्धिता वास्तविकता, इंग्लिश ऑग्यूमेंटेड रियलिटी AR। शब्दः आभासीय वास्तविकता, अर्थः आभासीया वास्तविकता, हिंदी आभासी वास्तविकता, इंग्लिश वर्चुअल रियलिटी VR। कृत्रिम बुद्धिः, रिपीट, शब्दः कृत्रिम बुद्धिः, अर्थः यांत्रिकी बुद्धिः, हिंदी कृत्रिम बुद्धिमत्ता, इंग्लिश आर्टिफिशियल इंटेलिजेंस AI। शब्दः डिजिटल प्रक्षेपणम्, अर्थः संगणक चित्र प्रदर्शनम्, हिंदी डिजिटल प्रक्षेपण, इंग्लिश डिजिटल प्रोजेक्शन। शब्दः संवादः, अर्थः वार्तालापः, हिंदी संवाद, इंग्लिश कन्वर्सेशन। शब्दः प्रौद्योगिकी, अर्थः तंत्रज्ञानम्, हिंदी प्रौद्योगिकी, इंग्लिश टेक्नोलॉजी। शब्दः उत्सुकता, अर्थः जिज्ञासा, हिंदी उत्सुकता, इंग्लिश क्यूरियोसिटी। शब्दः भाषणम्, अर्थः प्रवचनम्, हिंदी भाषण, इंग्लिश स्पीच। शब्दः उपकरणानि, अर्थः यंत्राणि, हिंदी उपकरण, इंग्लिश डिवाइसेस।
शब्दः अन्तर्जालम्। अर्थः अन्तर्जालम्। हिंदी संचार। इंग्लिश इंटरनेट। शब्दः योगदानम्। अर्थः सहयोगः। हिंदी योगदान। इंग्लिश कॉन्ट्रिब्यूशन। शब्दः अशुप्रतिक्रियाकूटः। अर्थः झटिति प्रतिक्रियायाः कूटः। हिंदी अशुप्रतिक्रिया कोड। इंग्लिश क्विक रिस्पॉन्स कोड। शब्दः विस्तृतम्। अर्थः विस्तारपूर्वकम्। हिंदी विस्तृतम्। इंग्लिश डिटेल्ड। शब्दः उपलब्धिः। अर्थः सिद्धिः। हिंदी उपलब्धि। इंग्लिश अचीवमेंट। शब्दः दैनन्दिनीजीवनम्। अर्थः दैनिक जीवनम्। हिंदी दैनिक जीवन। इंग्लिश डेली लाइफ। शब्दः शासनम्। अर्थः प्रशासनम्। हिंदी शासन। इंग्लिश गवर्नेंस। शब्दः इदानीं पृष्ठसंख्या 67। शब्दः शिक्षणम्। अर्थः विद्याप्रदानम्। हिंदी शिक्षण। इंग्लिश टीचिंग। शब्दः वित्तीय समावेशनम्। अर्थः धनविषयकः समावेशः। हिंदी वित्तीय समावेशन। इंग्लिश फाइनेंशियल इंक्लूजन। शब्दः आधारपत्रम्। अर्थः आधारः परिचयपत्रम्। हिंदी आधारपत्र। इंग्लिश आधार कार्ड। शब्दः प्रमाणपत्रम्। अर्थः साक्ष्यपत्रम्। हिंदी प्रमाणपत्र। इंग्लिश सर्टिफिकेट। शब्दः शुल्कम्। अर्थः करः। हिंदी शुल्क। इंग्लिश फी। शब्दः त्वरया। अर्थः शीघ्रम्। हिंदी जल्दी। इंग्लिश क्विकली। शब्दः जनधन योजना। अर्थः एका वित्तीय समावेशन योजना। हिंदी जनधन योजना। इंग्लिश जनधन फाइनेंशियल स्कीम। शब्दः अनुदानम्। अर्थः दानम्। हिंदी अनुदान। इंग्लिश ग्रांट। शब्दः शिक्षायाः माध्यमेन। अर्थः शिक्षणोपायेन। हिंदी शिक्षा के माध्यम से। इंग्लिश थ्रू एजुकेशन। शब्दः प्रचारणीयः। अर्थः प्रचारयोग्यः। हिंदी प्रचार योग्य। इंग्लिश वर्थ प्रोपोगेटिंग। शब्दः कृषिः। अर्थः कृषि कार्यम्। हिंदी खेती। इंग्लिश एग्रीकल्चर। शब्दः वाणिज्यम्। अर्थः व्यापारः। हिंदी व्यापार। इंग्लिश ट्रेड। शब्दः आजीविका। अर्थः व्यवसायः वृत्तिः च। हिंदी व्यवसाय। इंग्लिश एम्प्लॉयमेंट और ऑक्यूपेशन। शब्दः संगणक सुरक्षा। अर्थः जाल सुरक्षा। हिंदी साइबर सुरक्षा। इंग्लिश साइबर सिक्योरिटी। शब्दः डिजिटल बंधनम्। अर्थः डिजिटल बंधनम्। हिंदी डिजिटल बंधन। इंग्लिश डिजिटल अरेस्ट। शब्दः डिजिटल साक्षरता। अर्थः डिजिटल शिक्षा। हिंदी डिजिटल साक्षरता। इंग्लिश डिजिटल लिटरेसी। पृष्ठसंख्या 68। अत्र इदम् अवधेयम्। कत् प्रत्ययः। कत् प्रत्ययस्य प्रयोगः भूतकालार्थे कर्मवाच्ये भाववाच्ये च भवति। धात्वः द्विविधा भवन्ति। अकर्मकाः सकर्मकाः। यथा रामः पाठम् अपठत्। अत्र कर्ता कः? रामः।
अत्र कर्म किं पाठं, क्रिया का आपठम्। क्रियायाः सम्बन्धः केन सह अस्ति? रामेण सह अस्ति। अत्र क्रियायाः पुरुषवचनसम्बन्धः कर्तृपदेन सह अस्ति, परन्तु यदा कत् प्रत्ययः युज्यते तर्हि वाक्यं कर्मवाच्ये परिवर्तनीयं, यथा रामेण रावणः मारितः। यदा कत् प्रत्ययस्य प्रयोगः क्रियते तदा कर्तृ तृतीया कर्मणि च प्रथमा भवति। यथा बालकः पठति, कर्तृवाच्यं, बालकेन पाठः पठितः, कर्मवाच्यं। कता प्रत्ययस्य प्रयोगः त्रिषु लिङ्गेषु भवति: रूपनिर्माणं, चिह्नं, धातुः, जमा, कत् प्रत्ययः, समान, क्री, जमा, कत्, चिह्न, कृतः। इदानीं तालिका अस्ति। तालिकायाः 6 भागाः सन्ति। प्रथमः क्रमः, द्वितीय मूलधातुः, तृतीय कत् प्रत्यय, चतुर्थ कत् प्रत्यान्तं पदं पुल्लिङ्गं, पञ्च कत् प्रत्यान्तं पदं स्त्रीलिङ्गं, षड् कत् प्रत्यान्तं पदं नपुंसकलिङ्गम्। क्रमः 1. मूलधातुः युज्, कत् प्रत्यय युक्ता, कत् प्रत्यान्तं पदं पुल्लिङ्गं युक्तः, कत् प्रत्यान्तं पदं स्त्रीलिङ्गं युक्ता, कत् प्रत्यान्तं पदं नपुंसकलिङ्गं युक्तं। क्रमः 2. मूलधातुः भू, कत् प्रत्यय भूत्, कत् प्रत्यान्तं पदं पुल्लिङ्गं भूतः, कत् प्रत्यान्तं पदं स्त्रीलिङ्गं भूता, कत् प्रत्यान्तं पदं नपुंसकलिङ्गं भूतं। क्रमः 3. मूलधातुः विश्, कत् प्रत्यय विष्ट, कत् प्रत्यान्तं पदं पुल्लिङ्गं विष्टः, कत् प्रत्यान्तं पदं स्त्रीलिङ्गं विष्टा, कत् प्रत्यान्तं पदं नपुंसकलिङ्गं विष्टम्। क्रमः 4. मूलधातुः दा, कत् प्रत्यय दत्त, कत् प्रत्यान्तं पदं पुल्लिङ्गं दत्तः, कत् प्रत्यान्तं पदं स्त्रीलिङ्गं दत्ता, कत् प्रत्यान्तं पदं नपुंसकलिङ्गं दत्तं। क्रमः 5. मूलधातुः रक्ष, कत् प्रत्यय रक्षित, कत् प्रत्यान्तं पदं पुल्लिङ्गं रक्षितः, कत् प्रत्यान्तं पदं स्त्रीलिङ्गं रक्षिता, कत् प्रत्यान्तं पदं नपुंसकलिङ्गं रक्षितम्। इदानीं पृष्ठसङ्ख्यः 69। द्वितीय प्रत्ययः क्षत्रिप्रत्ययः। क्षत्रिप्रत्ययस्य प्रयोगः वर्तमानकाले कार्यं कुर्वन्तं जनं पदार्थं वा बोधयति। अस्य प्रयोगः केवलं परस्मैपदीभिः धातुभिः सह भवति। अस्य प्रयोगः 3 लिङ्गेषु भवति: रूपनिर्माणं, चिह्न, धातुः, जमा, क्षत्रिप्रत्ययः, सम, पठ, जमा, क्षत्रि, सम, पठन्। एतस्मिन् पृष्ठे अपि तालिका अस्ति। एतस्मिन् तालिकायाः 4 भागाः सन्ति। प्रथमं क्रमः, द्वितीय मूलधातुः, तृतीय लट्लकारः, चतुर्थ क्षत्रिप्रत्यान्तं पदम्। क्रमः 1. मूलधातुः दृश्, लट्लकारः पश्यति, क्षत्रिप्रत्यान्तं पदं पश्यन्। क्रमः 2. मूलधातुः क्री, लट्लकारः करोति, क्षत्रिप्रत्यान्तं पदं कुर्वन्। क्रमः 3. मूलधातुः ज्ञा, लट्लकारः जानाति, क्षत्रिप्रत्यान्तं पदं जानन्। क्रमः 4. मूलधातुः
इष् लट्लकारः इच्छति क्षत्रिप्रत्ययान्तं पदम् इच्छन् क्रमः 5 मूलधातुः गम् लट्लकारः गच्छति क्षत्रिप्रत्ययान्तं पदं गच्छन् अभ्यासात् जायते सिद्धिः प्रथमं पाठस्य आधारेण अधोलिखितानां प्रश्नानाम् उत्तराणि एकपदेन लिखत प्रश्न का प्रधानमंत्री संग्रहालये कीदृशी प्रौद्योगिकी प्रयुक्ता अस्ति प्रश्न ख होलोग्राम द्वारा कस्य भाषणं दृश्यते ग कस्याः प्रभावः दैनन्दिनीजीवने दृश्यते घ भारत सर्वकारस्य महत्त्वाकांक्षिणी योजना का अस्ति अंग फास्टैग इत्यस्य उपयोगेन कस्य संग्रहणं भवति द्वितीय पाठस्य आधारेण अधोलिखितानां प्रश्नानाम् उत्तराणि पूर्णवाक्येन लिखत का प्रधानमंत्री संग्रहालये कः डिजिटल प्रौद्योगिक्याः प्रदर्शिताः सन्ति ख जनाः किमर्थं संगणक अपराधेन पीडिताः भवन्ति का प्रधानमंत्री संग्रहालये काः डिजिटल प्रौद्योगिक्याः प्रदर्शिताः सन्ति ख जनाः किमर्थं संगणक अपराधेन पीडिताः भवन्ति पृष्ठसंख्या 70 गा यशिका डिजिलॉकर इत्यस्य उपयोगं कथं करोति घा डिजिटल भारतस्य वित्तीय समावेशने काः योजनाः सन्ति अंग डिजिटल भारते शिक्षायाः क्षेत्रे केषां पटलानाम् उपयोगः करणीयः च ग्राम्यक्षेत्रेषु डिजिटल सेवानां समस्या कथं निराकर्तुं शक्यते तृतीय अधः दत्तान् शब्दान् सम्यक् संयोजयत क्रमः शब्दः संयोजनीयः शब्दः क्रमः का शब्दः होलोग्राम संयोजनीयः शब्दः कृत्रिम बुद्धिः क्रमः ख यूपीआई संयोजनीयः शब्दः आभासीय वास्तविकता क्रमः ग डिजिलॉकर संयोजनीयः शब्दः शीघ्रं सुरक्षितं सुगमं च डिजिटल धनदेय प्रत्यर्पणम् क्रमः घ शब्दः फास्टैग संयोजनीयः शब्दः डिजिटल प्रमाणपत्रम् क्रमः अंगः शब्दः वीआर संयोजनीयः शब्दः राजमार्गेषु स्वचालित विधिना मार्गशुल्कस्य शीघ्रं संग्रहणम् चतुर्थ अधः प्रदत्त मंजूषात् शब्दान् चित्वा रिक्त स्थानानि पूरयत मंजूषा यूपीआई दीक्षा प्रधानमन्त्रिणः भाषणं स्वचालितं पारदर्शकं च जीवन का प्रधानमंत्री संग्रहालये होलोग्राम द्वारा रिक्तस्थानं दृश्यते ख डिजिटल भारतस्य आर्थिक समावेशनं सुगमं कर्तुं रिक्तस्थानं प्रणाली अस्ति ग डिजिटल शासनं रिक्तस्थानं सेवां प्रददाति घ डिजिटल भारतस्य शिक्षा क्षेत्रे रिक्तस्थानं नाम डिजिटल शैक्षिक मंचः अस्ति अंगः भारतस्य डिजिटल परिवर्तनं सर्वाणि रिक्तस्थानं क्षेत्राणि स्पृशति पृष्ठसंख्या 170 पंचः अधः अस्मिन् पाठे आगतानां शब्दान् आधारेण शब्दजालं प्रदत्तमस्ति अत्र वामतः दक्षिणम् उपरितः अधः च आधारं कृत्वा उदाहरण अनुसारं शब्दान् रेखाङ्कयत् वर्गचित्रजालम् डिजिलॉकर
डिजिलॉकर संवादयंत्र संवादयंत्र। षड् अधोलिखितान् शब्दान् वर्गद्वये विभाजत्। संगणकसम्बन्धाः असंगणकसम्बन्धाः च। यथा शब्दाः अन्तर्जालं, शिक्षिका, संगणकः, विद्यालयः, ई-पत्रं, पाठ्यपुस्तकं, डिजिटल लेखनी। सम्यक् उत्तरं चित्वा तालिकायां पूरयत्। पृष्ठसङ्ख्या 270। सप्तः अधोलिखितानि वाक्यानि पठित्वा शुद्धम् अशुद्धं वा इति चिह्नीकुरुत्। का होलोग्राम कृत्रिमबुद्धेः एकः प्रकारः अस्ति। ख वर्धित वास्तविकतायाः उपयोगिता ऐतिहासिकघटनानां प्रत्यक्ष अनुभवाय अस्ति। ग डिजिटल प्रक्षेपण मानचित्रं भारतस्य विकासयात्रां प्रदर्शयति। घ फास्टैग इति राजमार्गेषु स्वचलितविधिना मार्गशुल्कस्य शीघ्रं सङ्ग्रहणं करोति। अङ्ग डिजिलॉकर इत्यस्य माध्यमेन केवलम् आधारपत्रं सुरक्षितुं शक्यते। च भारतस्य डिजिटल परिवर्तनं केवलं शासने प्रभावं करोति, नागरिकजीवने न। छ उमङ्ग, माईगव, जैम इत्यादयः ई-शासनमञ्चाः सन्ति। अष्ट अव्यवस्थितान् वर्णान् शब्ददृष्ट्या व्यवस्थितरूपेण लिखत्। उदाहरणं व्ययवित्ती समाशनं सम वित्तीयसमावेशनम्। का कसङ्गणं, ख कार्वसरः, ग लयः विद्या, घ जिग्डिलॉर, अङ्ग शक्तसुम्। नव अधोलिखित परिच्छेदं पठित्वा प्रश्नानाम् उत्तराणि लिखत्। अद्यतने विज्ञानयुगे सर्वे मनुष्याः डिजिटल प्रौद्योगिक्याः प्रयोगं कुर्वन्ति। जनाः अन्तर्जालस्य, सचलदूरवाण्याः, सङ्गणकस्य च सहायेन शीघ्रं कार्याणि सम्पादयन्ति। विद्यार्थिनः अपि ई-अधिगम प्रणालीं स्वीकृत्य ज्ञानं वर्धयन्ति। प्रश्नः का अद्यतनं युगं कीदृशमस्ति। ख मानवाः केषां सहायेन कार्याणि शीघ्रं कुर्वन्ति। ग ई-अधिगम प्रणाल्याः प्रयोगं के कुर्वन्ति। पृष्ठसङ्ख्या 370। योग्यविस्तारः। एतस्मिन् पृष्ठे डिजिटल भारतस्य चिह्नम् अस्ति। डिजिटल भारतस्य ध्येयवाक्यमस्ति सशक्तीकरणार्थं शक्तिः। एतस्मिन् चित्रे तालिका अस्ति। तालिकायां द्विभागं स्तः। क्षेत्र अनुसारं भारते डिजिटल प्रगतिः। दीक्षा मंच ज्ञानविनिमयाय डिजिटल अवसंरचना। दीक्षा डिजिटल इंफ्रास्ट्रक्चर फॉर नॉलेज शेयरिंग। राष्ट्रीय अकादमिक निक्षेप गृहः नेशनल अकादमिक डिपॉजिटरी। ई-पाठशाला NCERT सामग्रीभिः युक्ता ई-पाठशाला। सर्वेभ्यः कृत्रिम बुद्धि अभियानम् AI for all। द्वितीय वित्तीय विनिमयः च एकीकृत विनिमय पटलम् UPI यूनिफाइड पेमेंट्स इंटरफेस। भीम अनुप्रयोगः इत्यस्य माध्यमेन सचल दूरवाण्याः माध्यमेन वा सरल विनिमयः। भीम ऐप। आधार सक्षम वित्तीय पद्धतिः AEPS। रुपे कार्ड स्वदेशी कार्ड प्रणाली रुपे। ई-रूपी डिजिटल वाउचर प्रणाली ई-रूपी। जनधन आधार दूरवाणी त्रयी जैम ट्रिनिटी। त्रिय आरोग्यम आयुष्मान
भारत डिजिटल अभियान स्वास्थ्य परिचय पत्रम ABDM कोविन कोविड टीकाकरण पंजीकरणम कोविन ई संजीवनी दूर स्वास्थ्य सेवा ई संजीवनी चतुर्थ शासनम डिजिलॉकर सुरक्षित प्रलेख संग्रह डिजिलॉकर मम शासनम जनसंवादाय माई गवर्नमेंट ई जनपद सेवा स्थानिकम शासनम ई डिस्ट्रिक्ट केंद्रीकृत प्रतिवेदन निस्तारण पर्यवेक्षण प्रणाली CPGRAMS पंच कृषि क्षेत्रम ई राष्ट्रीय कृषि आपणः ई नाम प्रधानमंत्री किसान सम्मान निधि PM किसान चल किसान संदेश सेवा M किसान कृषक सुविधा सेवा किसान सुविधा षड आजीविका निपुणता राष्ट्रीय आजीविका सेवा नेशनल कैरियर सर्विस निपुण भारत डिजिटल स्किल इंडिया डिजिटल कौशल मानचित्रण पटलम असीम पोर्टल ई निपुण भारत मंचः ई स्किल इंडिया पृष्ठ संख्या 74 सप्त न्याय व्यवस्था ई न्यायालयः ई कोर्ट्स राष्ट्रीय न्याय सांख्यिकी दत्तांशः गुच्छः NJDG अष्ट परिचयः सुरक्षा च अपराध अपराधी प्रत्यक्ष अभिज्ञान जाल प्रणाली CCTNS नव कर प्रणाली व्यवसायः च वस्तु सेवा कर पटलम GST पोर्टल सर्वकारस्य विपणि पटलम जैम पोर्टल उद्यम पंजीकरण पटलम उद्यम पोर्टल दश संप्रेषणं तंत्रज्ञानं च डिजिटल भारत अभियानम् आधुनिकस्य राष्ट्रस्य संजीवनी डिजिटल इंडिया भारतीय ज्ञान परंपरा छन्दः शास्त्रं पिंगलाचार्यः पिंगलस्य छन्दः शास्त्रे द्वयाधिक संख्या व्यवस्था बाइनरी नंबर सिस्टम निरूपिता अस्ति आर्यभट्टीयम् आर्यभट्टः आर्यभट्टेन प्रतिपादितः दशमलव संख्याया विधिः डेसिमल सिस्टम एवञ्च स्थानिक मूलक गणना विधि प्लेस वैल्यू नोटेशन आधुनिक संगणक गणनायाः मूलाधारोस्तः एतस्मिन् पृष्ठे एकं QR कूटम् अपि अस्ति अधिक सूचनार्थम् अधः प्रदत्तस्य QR कूटस्य उपयोगं कुर्वन्तु परियोजना कार्यम् प्रथमम् अधः प्रदत्त संपर्कचिह्नेन लिंक इत्यादेन अशु प्रतिक्रिया कूटमाध्यमेन QR कोड च प्रधानमंत्री संग्रहालयस्य आभासीयं भ्रमणं कृत्वा भारतस्य डिजिटल विकासं वर्णयत् संपर्कचिह्नं लिंकं https://www.pmsangrahalay.gov.in/virtual-tour अशु प्रतिक्रियाकूटः मध्ये प्रदत्त QR कूटम् अस्ति द्वितीय छात्राः समूहेषु विभक्ताः भवेयुः प्रत्येकं समूहः डिजिटल भारतस्य कस्याश्चित् योजनायाः प्रस्तुतिं करोतु धन्यवादः पाठः षष्ठः समाप्तः शृण्वन्तः आसन् अष्टकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम् वाचनस्वरः दीपकमिश्र ध्वन्याङ्कनं मोहम्मद फैजान खान निर्माणसहयोगः विनीतकुमार शर्मा निर्देशनं तथा निर्माणं विमलेश चौधरी एवं च प्रस्तुतिः CIET NCERT नवदेहली भारतम्।